ધ્વજા પ્રણામ. એક દો તીન સંખ્યા ગણ ક્રમાંક ક્ષયા ધ્યેય નિષ્ઠા
प्रजागर्तुतिव्रानिशम् दन्ता प्रजागर्तुतिव्रानिशम् विजेत्री जनसंहता कार्यशक्तिर् विजेत्री जनसंहता कार्यशक्तिर् विधायाश्च धर्मस्य संरक्षणम् विधायाश्च धर्मस्य संरक्षणम् परं वै भवन्नेतुमेतस्व राष्ट्रम् परं वै भवन्नेतुमेतस्व राष्ट्रम् प्रणाम। एक दो तीन संख्या गण क्रमांक एक पंद्रह गण क्रमांक दो पंद्रह घोष रक्षक आठ अन्य आठ ના એટલે નહીં મેળવે ના એટલે નહીં મેળવે